ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं जागृतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्या रणम् उपागम्या भ्रविद्रा भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वान रिन्वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं वहं जपे नित्यमक्षयं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनं मायुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्वा विवस्व भास्कर भुवनेश्वर सर्वेवात्मकोशा तेजस्वी रश्मि एष देवासुरागनालोकां पाती एष ब्रह्मा च विष्णुशिवस्क प्रजापति महेन्द्रोदन दलो यम सोमोह्य पाँ पितरो वसवः साध्याह्यश्विनौ मरुतो मनुः वायुर्वह्निः प्रजा प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यखगः सुवर्णसदृशो सुवर्णसदृशोभानुर्हिरण्यरेता दिवाकरः हरिदश्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मतनः शम्भुः स्तष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिर स्थफनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शङ्कः शिशिरनाशनः व्योमनाथस्तमो भेदी रुग्यजुस्सामपारगः गणवृष्टिरपां मित्रो भिन्द्यवीतिप्लवङ्गमः आतपीमण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा ग्रह नक्षत्रग्रहता मधिपो विश्व तेजसमाजस्वी द्वादात्म नमस्तु नम पूर्वाय गिरये पश्चिम आद्रिए नम ज्योतिर्गना पतए दिनाधिपत नम जया जय भद्रा हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारङ्गाय नमो नमः नमः नमाह पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोज्ञाय हिमाज्ञाय शत्रुघ्नाय मितात्मने कृतज्ञाय देवाय ज्योतिषां नमः तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमो रुचये लोकसाक्षिणे नाशयत्येश वैभूतं तदेव सृजति प्रभु पायत्येषा तपत्येषा वर्षत्येषा गबस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एव च फलं चैव वेदाश्चक्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व ईशारविः प्रभुः येन मापत्सु कृत्येषु कान्तारेषु उभयेषु च कीर्तयन्पुरुषः कच्चिन्नावसीदति राघवा पूजयस्वै मेघाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्ता तदागस्त्यो जगामाच यथागतम् एतच्छ्रुत्वा महातेजा नष्टशोकोऽभवत्तदा धारयामास सुप्रेतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष जप्त्वा तु परं हर्षमवाप्तवान् त्रिराचम्याशुचिर्भूत्वा धनुराधाय वीर्यवान् रावणं प्रेक्ष हृष्टात्मा युद्धाय समुपागतं सर्वयत्नेन महता भदे तस्य द्रुतोऽभवत् अतरविरवद निरीक्ष रामं मुदितमानः परमं प्रह्युष्यमानः निशिचरपतिसंशयं विदित्वा सुरगणमध्य गतो वचस्त्वरेति इति आदित्यहृदयं सम्पूर्णम्